दशमोऽध्यायः शुम्भवधः ध्यानम् ॐ उत्तहेमरुचिराम् रविचन्द्रवह्नि नेत्रान्धनुश्चरयुताङ्कुशपाचशूलम् रम्यैर्भुजैश्च दधतीम् शिवशक्तिरूपां कामेश्वरीम् हृदि भजामि धृतेन्दुलेखाम् ओषिरुवाच निशुम्भन्निहतम् दृष्ट्वा भ्रातरं प्राणसम्मितम् हन्यमानम् हन्यमानं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेऽपदुष्टे त्वम् मा दुर्गे गर्वमावह अन्यासाम् बलमाश्रित्य युध्यसे चातिमानिनी देव्युवाच एकैवाहम् जगत्यत्र द्वितीया काममापरा दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनो तदाम्बिका देव्युवाच अहम् विभूत्या बहुभिरिहरूपैर्यदास्थिता तत्संहृतम् मयैकैव ठायाज स्थिरोषिर्वाच तत प्रववृते युद्ध दिव्या शुंभस्ोभ पश्यतादेवानासुरा चारुण शरवर्षैषितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभोद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचेयान्यथाम्बिका बभञ्जतानि दैत्येन्दस्तत्प्रतीघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीमाच्छादयतसोऽसुरः सापि तत्कुपिता देवी, तत्कु देवी धनुश्चिच्छेदचेषुभिः